ओम श्री महागणाधिपति नमः श्री गुरुभ्यो नमः। हरि अष्टकम् हरि अने रेंडु अक्षराल महिम चेप्पनलवि कादु। भूप्रदक्षिण चेसिन पुण्यमु तीर्थ स्नानमुल पुण्यमु ई हरि अने रेंडु अक्षराल स्तोत्रम वल्ल कलुगुतुंदि। గోదాన పుణ్యము సువర్ణదాన పుణ్యము మొదలగు ఎన్నో రకాల పుణ్యం లభిస్తుందని పెద్దలు చెప్తున్నారు। శుభమస్తు। మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి। నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను, వాటిని విని భగవంతుని కృపకు పాత్రలు కండి, వివిధ రకాల ప్రయోజనాలను పొందండి। థ్యాంక్ యూ। श्री हर्यष्टकम् हरिर्हति पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः स गंगा स गया सेतुः स काशी स च पुष्करम् जिह्वाग्रे वर्तते यस्य हरिरित्यक्षरद्वयम् वाराणस्यां कुरुक्षेत्रे नैमिषारण्य एव च यत्कृतं तेन यत्प्रोक्तं हरिरित्यक्षरद्वयं पृथिव्यां यानि तीर्थानि पुण्यान्यायतनानि च तानि सर्वाण्यशेषाणि हरिरित्यक्षरद्वयं गवां कोटिसहस्राणि हेमकन्यासहस्रकं दत्तं चात्तेन येनोक्तम् हरिरित्यक्षरद्वयम् ऋग्वेदोऽथ यजुर्वेदः सामवेदोऽप्यथर्वणः अधीतस्तेन येनोक्तम् हरिरित्यक्षरद्वयम् अश्वमेधर्महायज्ञ नरमेधैस्तथैव च इष्टं स्यात्तेन येनोक्तम् हरिरित्यक्षरद्वयम् प्राणः प्रयाणपाधेयम् संसारव्याधिनाशनम् दुःखात्यन्तपरित्राणां हरिरित्यक्षरद्वयम् बद्धपरिकरस्तेन मोक्षाय गमनं प्रति सकृदुच्चारितं येन हरिरित्यक्षरद्वयम् हर्यष्टकमिदं पुण्यं प्रातरुत्थाय यः पठेत् आयुष्यं बलमारोग्यम् यशो वृद्धिश्रियावहम् प्रह्लादेन कृतं स्तोत्रं दुःखसागरशोषणं यः पठेत् स नरतो याति तद्विष्णो परमं पदम् इति प्रह्लादकृतं श्रीहर्यष्टकम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। सर्वं श्रीकृष्णार्पणमस्तु।